प्राण प्रतिष्ठापना सिद्ध्यन्ते ध्याने वियोगः ओम कर्ता भोगितभोगवल्लभसुभागवान्ते पादसवच्चलभव मणिदानं प्योजपञ्चभानां प्राणां समानां प्रेमाण्यां देवी भाराकरुणावो सुखदै प्राणप्रतिष्ठानः ओम भ्रान्ति सौम्या भावानाजिज्ञासालक्ष्यं ओम तत्परं प्राण आवाहिता तपयोरां अर्चनं अधिष्ठान देवतां महालक्ष्मी देवतां प्राणः मम प्राणः महालक्ष्मी देवतां जीवः मम जीवः वाक् अनुजो चत्वारोत्वासरूपेण अधिराज्ञा अस्मिन् कलहे सुतप्यं स्वाहा असुरेजे परमपदमं प्राणोधि भोगं योपक्षेम सूर्यवन्ते प्रदेयं स्वामी सर्वजगन्नायके यावत् पूजां पारकं तावत्त्वं प्रतिपालय कलशीत् विप्रतिदिक्रो तत्र आवाहितो वा स्थापितो वा सन्निहितो वा सन्निरुद्धो वा अवकुपितो वा शान्तो वा वरदो वा सुप्रीतो वा सुप्रसन्नो वा प्राणप्रतिष्ठापना मुहूर्तः सुमुहूर्तो सुप्रतिष्ठितमस्तु प्राणप्रतिष्ठापनाकाले यथाशक्ति नैवेद्यविनियोगः ओम विश्वामित्रभिः देवता गायत्री भगवन्तः मृतत्वादुपेनः परिचयामि अमृतमस्तु ततो भक्तमदीत्वाः ओम प्राणो बाणो ज्ञानो धनसमान सप्राणश्री प्राणप्रतिष्ठापनासमये महालक्ष्मीम यथाशक्ति काश्मीरफलनैवेद्यं निवेदयामि मध्ये मध्ये सर्वोपचारपूजां समर्पयामि अतः द्वारपालकपूजां च करिष्ये ओम पूर्वद्वारे पूर्वद्वारे वार्ष्के नमः जयाय नमः विजयाय नमः दक्षिणद्वारे वार्ष्के नमः नन्दाय नमः सुनन्दाय नमः पश्चिमद्वारे वार्ष्के नमः कुमराय नमः कुमराक्षाय नमः तन्नद्देवादिकार्षि ओम भगवान् धनलक्ष्मी देवता महालक्ष्मी नमः द्वारपालपूजां समर्पयामि पीठपूजां च करिष्ये पीठस्वरूपायादाशक्ये नमः आदिकूर्माय नमः दक्षिणे शिरोधरे नमः सिंहाय नमः सिंहासनस्याग्ने कोणे कूर्माय नमः नैऋत्ये कोणे ज्ञानाय नमः वायुव्ये कोणे वैराग्याय नमः ईशान्ये कोणे ऐश्वर्याय नमः पूर्वदिशे धर्माय नमः उत्तरदिशे ऐश्वर्याय नमः पीठमध्ये मुखाय नमः नारायण नमः अग्रेभ्यो नमः केसरेभ्यो नमः कर्णिकाय नमः कर्णिकामध्ये सत्त्वाय नमः रत्नपदे नमः तमपदे नमः सूर्यमण्डलाय नमः सूर्यमण्डलाय नमः सौमण्डलाय नमः सौमण्डलविष्णवे नमः वनिमण्डलाय नमः वनिमण्डलाधीश्वरदेवाय श्री दर्शनाकृष्णदेवताभ्यो नमः पीठपूजां समर्पयामि दिक्पालपूजां च करिष्ये पितराय नमः अग्ने नमः यमाय नमः नीरपदे नमः वरुणाय नमः वायुवे नमः कुबेराय नमः ईशानाय नमः तन्मध्ये श्री आवाहिता महालक्ष्मी नमः दिक्पालपूजां समर्पयामि ध्यानवाहनानि षोडशोपचारपूजां च करिष्ये ಎಲ್ಲರೂ ಧ್ಯಾನ ಮಾಡಿಕೊಳ್ಳಿ ಹೇಳ್ಕೋಬೇಕು ಸಿದ್ಧಲಕ್ಷ್ಮಿ ಮೋಕ್ಷಲಕ್ಷ್ಮಿ ಜಯಲಕ್ಷ್ಮಿ ಸರಸ್ವತಿ ಶ್ರೀಲಕ್ಷ್ಮಿ ವರಲಕ್ಷ್ಮಿ ಪ್ರಸೀದ ದೇವಿ ಉಪಾಸ್ಮಯೇ ಮನಸ್ಸಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡಿಕೊಂಡು ಅಕ್ಷತೆನ ನಿಮ್ಮ ಬಳಿ ಇರುವಂತಹ ಸಾಯಿನಾಗಿರ್ಬೋದು ವೇದಿಕೆಗೆ ಹಾಕಬೇಕು ಓಂ ಶ್ರೀ ವರಮಹಾಲಕ್ಷ್ಮೀ ನಮಃ ಓಂ ಶ್ರೀ अष्टमहालक्ष्मी नमः ध्यायामि ध्यान समर्पयामि अति अक्षरे मात्र पूजा ಮಾಡಿ आवाहयामि रत्नमय सिंहासनं समर्पयामि प्रभु स्वागतं पादारविन्दयोः माध्यम उद्धरणेत्रे देवರಿಗೆ ತೋರಿಸಿ ಪೂರ್ವೋತ್ತರಣಿನ ಆರ್ಕೆ ಮಾತನಾಡಿ ಓಂ ಶ್ರೀ ವರಮಹಾಲಕ್ಷ್ಮೀ ನಮಃ ಓಂ ಶ್ರೀ ಸಂಕಷ್ಟಹರಣೇ ನಮಃ ಓಂ ಶ್ರೀ अष्टमहालक्ष्मी नमः पादारविन्दयोः माध्यम समर्पयामि हस्तयोः समर्पयामि ओके आसने समर्पयामि समयामि औपचारिक प्रोक्षणस्थाने विनियोगः ओम आपो विष्णाभ्यो भूतेतनाः अहेरणाय युज्यते योगस्य मूलमस्य भावे मक्कडबम्मा अस्मारकमो यत्यक्षयाय युज्यः आपो जगेराजनः शुद्धोदक स्नानं समर्पयामि अतः क्षीराभिषेके विनियोगः ಕೊಡಿ